ॐ श्रीगणेशाय नमः अथ श्रीरामरक्षास्तोत्रम् अथ विनियोगः ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीतासक्तिः श्रीमान् हनुमान्कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्र पाठे विनियोगः अथ ध्यानम् ॐ ध्यायेद्दाजानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल् लोचनं नीरदाभं नानालङ्कारदीप्तम् दधत दधतमुरुजटा मण्डलं रामचन्द्रम् ॐ चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनासनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूण धनुरबाण पाणिं नक्तञ्चरान्तकम् स्वलीलया जगत्रातु माविर्भूतमजं विभुं रामरक्षां पठित् प्राज्ञः पापगनीं सर्वकामदां शिरोमे राघवः पात। पातु भालं दशरथात्मजः कौसल्येयौ दृशौ पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जेह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकारमुखः करौ सीतापतिः पातु हृदयं जामदगन्यजेत् मध्यं पातु खरद्ध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेषः कटीपातु हनुमत्प्रभु ऊरोघुत पाऊ रक्षकु विनाशक जात्त जंघे दस मुखातक पाद विभीषण श्रीदाखिल वपु एताबलोपेता यती पठेत सचिरायु सुखी पुत्री विजयी विनयी भवे पाताल भूत म चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौसिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान्सनः प्रभु तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दन्तौ तापशौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम्

सलक्ष्मण रामो दशरथी सूरो लक्ष्माननचरो वली कस्थ पुष्पूर्णा कौसल्येघुत वेदात येशराणपुरषोत्तम जानकी वल्लभ सीमा प्रमेयपराक्रमेता जप नि मदभक्त मदभक्तः विद अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पदमाक्षं पीतवाशं नाम नामभिर्दिव्यैर्न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्र सत्यसं दशरथतन श्याम शांतमूर्ति वंदेलोकाम रघुकुलक राघव रावणारीम रायभद्रा रामचंद्रा वेधसे रघुनाथयथा सीताया पतए नमरामुनंदन राम श्रीराम राम भरताग्रज राम, श्री राम राम, राम श्रीराम रामरणकरकस राम राम श्री राम राम रामसरणं भव राम राम चंद्र श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा श्री राम चंद्र श्री राम चंद्र श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतरे तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजबम्मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजम्बा नरयूथमुख्यं श्रीरामदूतं शरणं प्रबद्धे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वशम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहितानि सा चर्चमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दा रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रे रामे मनोरमे सहस्रनाम तत्ल्यम वरानने राम रामेति रे रामे मनोरमे सहस्रनाम तत्ल्यम वरानने इति श्री कौशिक मुनि विरचित रक्षा रक्षास्त्रोत्र संपूर्ण तो प्रिय मित्रों आपको यह वीडियो अत्यंत ही उत्तम प्रिय लगी होगी आप हमारे यूट्यूब चैनल को सब्सक्राइब अवश्य करें और इस वीडियो को लाइक करें शेयर करें जय माता दी जय श्री कृष्णा राधे राधे